उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। मातः समस्तजगतां मधुकैटभारेर्वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रुतजनप्रियदानशीले श्रीवेङ्कटेश जगिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे अत्र्यादिसप्तर्षयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाब्जभवषण्मुखवासवाम् त्रैविक्रमादिचरितम् विबुधा स्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेळपूगद्रुमादिषु मनोहरपालिकानाम् आवातिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथकेलिशुकाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाषा समग्रमसकृत्करचारुरम्यम् शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धशङ्कारगीतनिरतैः सहसेवनाय निर्यात्युपान्तसरसीकमलोदरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम्। योषागणेन वरदद्धि विमथ्यमाने घोषालकेषु दधिमन्धनतीव्रघोषाः रोषात्कलिम् विदधते ककुभश्च कुम्भाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पद्मेशमित्रहृतपत्रगताविवर्गाः हर्तुम् श्रियम् कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखरविभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकजगैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करनिका प्रवनिर्मलाङ्गाः श्रेयोऽर्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्त्यवनवेत्र हतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचल वेङ्कटाद्रिनानागणाद्रिवृषभ त्रिवृषाद्रिमुख्याम् आख्यान् निशम् पतन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथभवानाथ बद्धाञ्जलि प्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटीषु देवि हगराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकार महिमादिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यसौर्यस्वर्भानुकेतुदिविषत् परिषत् प्रधानाः त्वद्दासदासतरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिपरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निजान्तरङ्गाः कल्पागमाकलनयाकुलताम् लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। स्वर्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीम् परमाम् सृजन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवाधिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्तकरुणादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्ससिंह शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोल नृसिंहवर्णिन् स्वामिन् परस्पथदबोधन रामचन्द्रान् शेषां शरामगतुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गघनसार सुगन्धतीर्थम् दिव्यं विहत्सरजमघटेषु पूर्णम् धृत्वाद्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। प्रज्ञाम् परार्थसुलभाम् परमाम् प्रसूते कमलाकुचोजुककुङ्कुमतो नियत परमाम् प्रसूते कमलाकुचोजुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलागतलोचनलोकपते विजयी भव वेङ्कटशैलपते। सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरणागत वत्सल सारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमतेर्जनताभिमताधिगदानरतात् परदेवतया गदिता निगमैः कमलादयितान्न परं कलगे कलवेणुरवावसगोपवधूशतकोटिभृतात् स्मरकोटिसमात् प्रतिवल्लभिकाभिमतात् सुखदात् वसुदेव सुतान्न परं कलगे। अभिराम गुणाकर दाशरथे जगदेक धनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे। अवनीतनया कमनीय करं मृजनीकर चारु मुखाम्बुरुहम् रजनीचर राजदमो मिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघजरम् अपहाय रघूद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरदस्ते पदां भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्वत्वं शेषशैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन् कृपाजलनिधे कृत सर्वलोक सर्वज्ञ शक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभा श्रुतपारिजात श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आनो पुनार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्य सदानुभवनेऽपि नवानुभाव्यौ। श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्परसान्द्ररागसौरभ्य निर्भर सरोरुहसाम्यवार्ताम् सम्यक्षुसाहसपदेषु विलेखयन्तौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। रेखामगध्वजसुधाकलशातपत्रवज्राङ्कुशा कुरहकल्पकशङ्खचक्रैः भव्यैरलङ्कृतदलौ परतत्त्वचिह्नैः श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांशुभिरुतस्तु सुशाङ्कभासौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्याम् संवाहनेऽपि सपरिक्रममादधानौ कान्ताववाङ्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। लक्ष्मीमहीतदलरूपनिजानुभावनीलादिदिव्यमहिषी पल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। नित्यानमद्विधि शिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमः प्ररोहैः नीराजनाविधिमुदानमुपादधानौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। विष्णोः पदे परम इत्युदितः प्रशंसौ यो मध्व उत्सयति भोग्यतया पिपात्तौ भूयस्तथेति तव पाणितलप्रतिष्ठौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। पार्थागतत्सदृशसारथिनात्वगेव योदर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। मन्मूर्ध्निकालियफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनाम् चित्तेऽप्यनन्यमनसाम् सममाहितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। अम्लानहृष्कदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातुस्तनाविवशिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्कञ्चलेन सौम्यौ भगल्त्रमुनिना मम दर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेगतया स्फुरन्त्या नित्याश्रितागनिरवद्य गुणागतुभ्यम् श्याङ्किङ्करो वृषगिरीश न जातु मह्यम् श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसुभ्रू विभ्रमचक्षुषे चक्षुषे सर्वलोकानाम् वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रगे मङ्गलानाम् निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयव सौन्दर्य सम्पदा सर्वचेतसा सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवध्याय सत्यानन्द चिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्त्यवतरोपाय वेङ्कटेशाय मङ्गलम्। प्रागस्पदरणो पुंसाम् शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वम् वेङ्कटेशाय मङ्गलम् स्रक्भूषाम्बरहेतीनाम् सुषवावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। तस्मात् जाता अजावयः यत्पुरुषं यदभुः कपिभाव्यकल्पयन् मुखं किमस्य कौ बाहु काहूरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरूतस्य यद्वैश्यः पथ्यागो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत। पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः पवित्रान् प्रतिशश्चरस्रः तमेवं विद्वानमृतगिह भवति नान्यः पन्थाययाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनादं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोगः पृथिव्यैव सा च विश्वकर्मणः समवर्तनाधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यते गुणाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् परीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्यातपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋजम् ब्राह्मम् जनयन्तः देवा अग्रे जगद्ब्रुवन् यस्यैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्वरे लक्ष्मीश्च पत्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं प्रभुं पर्याप्त्या अनन्तरायाय सर्वस्तोमोऽतिरात्र उत्तममहर्भवति सर्वस्याप्ति सर्वस्य मुक्ते सर्वमेव तेनाप्नोति सर्वं न जयति। மாரெல்லாம் நீங்கள் மும்மாறு பெய்து ஓங்குபுரம் சென்னலோடு கைலோல கோதில் பொறிவண்ட கண்படைப்பா தேங்காதே புக்கரந்த சேத்தமளவத்தை வாங்க குடம் நிறைக்கும் வள்ளல் பெரும்பசுக்கள் நீங்காது செல்வம் நிறைந்தேலோரம்பாவாய். கண்ணான் நுனிகை கரவேல் ஆயுள் பக்குவம் கொடாத்தேரி முதல் போய்மை கருத்து வாயன் போலடை பற்பராபன் கொள்கிறேன். மென்னை வளம் श्रीशैलेशदया पात्रं दीभक्त्यादिगुणार्णवनतेन्द्रप्रवणं वन्दोरं न मातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनित्तमच्युतपदां रुक्मरुक्मव्यामोहतस्थितिरानतृणायमेने अस्मद्गुरोर्भगवतोऽस्य देकसिन्धोः रामानुजस्य शरणौ शरणं प्रपद्ये। मातापितायुपतेस्तनया विभूतिः सर्वं देवनियमेन मदम्बवानाम् आद्यस्य नकुलपतेर्भूषाभिरामं श्रीमत्तदङ्गेवहं नमामि मूर्धना भूतं जरस्य महजाक्षे भक्तनाथसि भक्तिकारकुलशेखरयोगिवाः भक्ताङ्ग्रेण परकालतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमनिं नमतोऽस्मि नित्यं तमेव मध्या परवासुदेवं रङ्गेशयं राघवपर्वनीयं प्राभोदिन्द्यो गुरुशक्तिमालं भक्तान्द्रेणं भगवन्तमेधो मण्डं गुडियन्तरमामरघोर्मन्योषे தொண்டரடிப்புடுவண்ணகரம் வண்ணவனத்தோல் கண்ணரங்கத்தம்மானை கலினத்தம் உதித்தவோ கதிரவன் குணதிகச்சிகரன் வந்தனந்தான் கனருலகன் மதுபாலயம் பொருபாய் மதுபெருந்தொழின மாமலரல்லான் எதிர்திசைந்தனரவரடங்குகுந்தாயிருந்தலைப்பேக்கண்ணன்புடையுடமுறகும் அதிர்கடல் அலகடல் போன் முதலெங்கும் மரங்கத்தம்மா பள்ளி எழுந்தருளாய் கொடுமிகை வந்தனேந்தான் கனருலகன்னதகாலயம் மதுவிருந்தொழிக மாமலரெல்லாம் வந்து வந்தேந்தே தீர்த்தமும்படியுடமுருகும் அதிர்தலகடல் போன்னுதலெங்கும் அரங்கத்தம்மா பள்ளி எழுந்தருளாய். உள்ளகன் கொழுமலரணவி கூந்தது குணது சவாருடவிடவோ ஈந்தனுமலரணை பள்ளி கொள்ளண்ணம் ஈந்தமுனை இந்த தவிரம் விளங்கிய முதலையின் விளம்புற வேழ்வாய் வெள்ளையரகன்புடத்தனுக்கணுங்கி அழுங்கிய ஆணின் அருந்துயர்கெடுத்த அரங்கத்தம்மா பள்ளி எழுந்தருளாய். பரந்தோதிகையெல்லாம் புண்ணியதாரக விண்ணோதங்கி கடவுள் ரகுத்தன் பனிமதீவனோ வாயுருலகன்னதபைந்தோழன் பாறைகள் நாராவை வரை கூர்ந்தது மாறுதமிதுவோ அடலுளிதிகள் திருதிகரியன் தடக்கை அரங்கத்தம்மா பள்ளி எழுந்தருளாய். மேதிகள் தலவிதமாயர்கள் தேன்குயலோகிதம் விடவனி குரலம் ஈட்டிகை சிலிசை பரந்தளவேலு இருந்தன சிடம் தினமிரங்களர்கள் ஆட்டிய வருசில வானவரேரே மாமுனி வேள்வியை காத்து அவபிரதமாட்டிய அடுதிரல் அயோத்தியம் அரசே அரங்கத்தம்மா பள்ளி எழுந்தருளாய். புத்தளம் பூம்பொயில்களின்வாய் கோயித்து தங்கள் புகுந்தது புலரி கலந்தது குணதிசை கதகடலரவம் கலிவண்டு மியத்திய கலம்பகம் கலந்தொடையில் கொண்டடியின பணிவான் அமரர்கள் புகுந்தனராதுரலம்மா இலங்கையர்கோன் வழிபாடு செய்கோயில் எம்பெருமான் பள்ளி எழுந்தருளாய். பனிடம் தேரடும் இவரோ இறையவர் பதிரொரு விடையரும் இவரோ மறுவுய மயிலன அருமுகன் இவனோ மருதனம் வகுக்கலம் வந்து ரவியோடாடலும் பாடலும் தேரும் குமரதண்டம் புகுந்தேண்டிய வெள்ளம் அறுவரை அணையனின் கோயில் முன்னிவரோ அரங்கத்தம்மா பள்ளி எழுந்தருளாய. கூட்டங்களிவையோ அருந்தவ முனிவர் வருவரு விவரோ இந்திரனானகம் தானம் வந்திவனோ எம்பெருமானு கோயிலின். மெச்சாதரன் நோக்கா இயப்பரும் மயங்கினர் திருவடி தொழுவான் அந்தரம்பாரில் நமத்திருவோ அரங்கத்தம்மா வள்ளி எழுந்தருளாயே. மாணிஜ கபிலன் கண்ணாடி முதல எம்பெருமான் படுமை கலங்காண்டற்கு புகுந்தனருவரோ தோன்னீரவையும் துணங்கொழி மரப்பே அம்பரதரத்தில் நின்னகல் இன்னருள் போய் அரங்கத்தம்மா வள்ளி எழுந்தருளாயே. எத்தன் மக்களே ஆழ்குழல் முழுமோடு சிறுகைமே சீரங்கள் பாடிவர் கிண்ணர்கள் கந்தருவரவர் கண்களுடன் சாரணையக்கர் சித்தரும் மயங்கினர் திருவடி தொழுவான் ஆதிரவர்க்கு நாளோலக்கமருளா ரங்கத்தம்மா வள்ளி எழுந்தருளாயே. மணந்தனைவையோ கதிரவந்தனைகளில் முளைத்தனேவனோ உடையடகார் சிறுகைகள் பகிர்ந்து தருகி துகளடித்தேடந்து தோன்னியதோள் தொண்டரடிப்பொடி என்னும் அடியனை அழியனன் அரளி உன்னடியாட்காட்படுத்தாய் வள்ளி எழுந்தருளாயே. கமலங்கள் மலர்ந்தனைவையோ கதிரவந்தனைகளில் முளைத்தனிவனோ உடையடகார் சிறுகைகள் பகிர்ந்து தருகி துகளடித்தேரிட சூழ்நிலையம் பொழிந்து தோன்னியதோள் தொண்டரடிப்பொடி என்னும் அடியனை அழியன் அரளி உன்னடியாட்காட்படுத்தாய் வள்ளி எழுந்தருளாயே. பாடிக்கொடுத்தால் மாலை பூமாலை ஓடு கொடுத்தால் கொடுத்தையுடைய கொள்பாவை மதிநரைந்தனால் நீராட போது வேறு போதுமினோனே தேர்மல்கமாய்ப்பாடு எல்வச்சிறுமீர்கள் கூர்வேல் கொடுந்தோலம் நந்தரோபன் முகயான் சோத இளஞ்சிங்கம் கார் மேனை செங்கன் கதிர்மதியம் போல் முகத்தான் நாராயணனே நமக்கே மனதரவான் களம் மார்கழி நீராட மகிழ்ந்தேலோரம்பாவ மன்னவனமதுரைந்தனை பொய்யபெரு நீர் யமுனை துறவனை ஆயர் குலத்துறை தோன்றும் மணி விளக்கை தாழை குடல் விளக்கம் எய்த தாமோதரமாய் வந்த நாம் தோமலர் கோவித் தொழுது வாயினாள் பாடு மனத்தினால் சிந்திக்கா தோய பிழையும் முகதிரவான் நின்றனவும் தேனில் தோசாகும் வெப்பேலோரம்பாவான் கொள்ளரகன் கோவிலேன் எல்லாவலுகங்கன் பேரவன் கேட்டுலகோ இல்லாய் எழுந்துவாய் பெய்மொழி கள்ளச்சகடங்கள கையக்கால வித்தனை உள்ளத்துக் கொண்ட முனிவர்களும் யோகிகளும் மெல்ல இழந்தறிகின்ற பேரரவம் உள்ளம் புகுந்து குளிர்ந்தேலோரம்பாவாய் மானை சாத்தான் கலந்த வேதன பேச்சுலகம் கேட்டுலையோ பேர் பெண்ணே காசம் பிறப்பும் கலகலப்ப தைலரவம் கேட்டிலையோ நாயக பெண் பிள்ளாய் நாராயணன் மூர்த்தி கேசவனை பாடவம் நீ கேட்டே கிடத்தியோ கேசவுடையாய் திரவேலோரம்பானம் வெள்ளம் நெருவுகிறவேடு நெய்வான் பரந்தனவான் மிக்குள்ள பிள்ளைகளும் போவான் போகின் நாரே போகாமல் யாத்தே உன்னை கூவான் எழுந்திராய் பாடிப்பற கொண்டு மாவாய் பிளந்தானை மல்லர மாட்டியா தேவாதி தேவனைச் சென்று நாம் சேவித்தால் ஆவன் நாராயந்தருளேலோ விளக்கறியாது வந்தமை குயிலனமேல் கந்தளரும் மாமான் மகளே மனைக்கரவந்தால் பிறவாய் மாமீர உலகில் உமையோ அன்று செவிடோ அனந்தலோ ஏம பெருந்துயில் மந்திரப்பட்டாலோ மாமா என் மாதவன் வைகுந்தரன் என்ன நாமம் பலவும் நவின்னேலோ ரம்பாவர்க்கும் புகழ்ந்தவம்மனாய் மாத்தவன் தாராரோ வாசல் திறவாதார் மாத்தத்துவாய் விடுவாராயணன் நம்மால் போற்றப்பரதலும் புண்ணியனால் கோற்றத்தின் வாழ்வேந்த கும்பகர்ணனும் தோற்றமுனக்கே பிறந்து இல்லான் தந்தானோ ஆற்றல் அனந்துடையாய் அரங்கலமே தேற்றமாய் வந்து திரவேலோ ரம்பாவாய் கரவை கரங்கள் பல்கரந்து சொத்தா திரளைய சென்னைகளை செய்ய ஒத்த ஒன்னில் ராத கோவலகம் பொற்கொடிய புத்தர உலகல் புடமையிலோ எல்லாரும் வந்து நின் முற்றம் புகுந்த முகில் வண்ணன் பேர் பாடா சிற்றாதே பேசாதே செல்வ பெண்டாட்டி நேற்று குரங்கும் பொருளேலோரம்பாவாய் பெருமை கண்ணை கிறங்கு நினைத்த முளவையோ நின்றுபால் சோர அனைத்தெல்லாம் சேரா கண்ண செல்வன் தங்காய் மனைத்தலைவியனின் வாயில் இலங்கை கோமானைச் சத்தா மனத்தை கிணியானை பாடவும் நீ வாய் திரவாய் இனித்தாய் எழுந்திராய் இதென்ன வேறுறக்கம் அனைத்துள்ளத்தார் அறிந்தேலோரம்பாவாய் கீண்டானை கொள்ளாரக்கடை கிள்ளி கலந்தானை கீர்த்தனை பாடி போய் பிள்ளைகள் எல்லாரும் பாவை கலந்துக்கார் எள்ளி ஐந்தவியாய் உள்ளஞ்சிலம்பினகான் போதரை கண்ணினாய் கொள்ள குளிர குடைந்து நீராடாது பள்ளி கிடத்தியோ பாவாய் நீ நன்னாளால் கள்ளம் தவந்து கலந்தேலோரம் தத்தவாவியோ செங்கல் நீர் வாய் நெய்ந்தாம் பல்வாய் கோம்பினகான் செங்கல் பொடி கூற வெண்பல் தவத்தவர் தங்கள் திருக்கோயில் செங்கிடுவான் வாய் பேசும் நங்கா எழுந்திராய் நானா தானா உடையார் தங்குட சக்கரமேந்தும் தடக்கையன் பங்கைய கண்ணானை பாடேலோரம்பாவாய் என்ன முரங்கதியோ சில்லன்னவேன் மின்னங்கவீர் போதருகின்றேன் அல்லகங்கத்தொடகள் பண்டே என் வாய்வதம் பள்ளீர்கள் நீங்களே நானேதான் நீ போதாய் உனக்கென்ன வேருடைய எல்லாரும் போந்தாரோ போந்தார் போந்தென்னிக்கொள் வல்லானை கொன்னானை மாற்றானை மாற்றழைக்க வல்லானை மாயனை பாடேலோரம்பாவாய் நந்தகோபுரவே கோயில் காப்பானே குடித்தோர் நந்தோரண வாசல் காப்பானே மணிக்கட வந்தால் திறவாய் வண்ணன் என்னலேவாய் நேர்ந்தான் துயமாய் வந்தோம் துழப்பாடுவான் வாயால் முன்னம் முன்னம் மாற்றாதே அம்மா நீ நேசி நிலைக்கதவம் நீ கோபுரவே கோயில் காப்பானே குடித்தோர் நந்தோரண வாசல் காப்பானே மணிக்கட வந்தால் திறவாய் மணிவண்ணன் என்னலேவாய் நேர்ந்தான் துயமாய் வந்தோம் திரழப்பாடுவான் வாயால் முன்னம் முன்னம் மாற்றாதே அம்மா நீ நேசி நிலைக்கதவம் நீ கேளோரம்பாவாய் கண்ணீரே கோயரும் செய்யும் அந்தருவான் நந்தகோபாலா எழுந்திராய் உம்மனார்க்கெல்லாம் கொய்ந்தே உலகளக்கே உலகளந்தா உம்பருகோமானே உறங்காதிருந்திராய் செம்பற்கலடிச் செல்வா பலதேவா உம்பியும் நீ முறங்கேலோரம்பாவாய் தோல் வளையன் நந்தகோபாலன் மருமகளே பின்னாய் கந்தங்கமயம் கோயிலே கலதிரவாய் வந்தெங்கம் கோயிலே பல்கால் வீரணங்கள் கோவினகான் மந்தார் விரலை உண்மை துணன் பேர் பாட செந்தாமரை கையால் சீரார் வளை உழைப்பா வந்து திரவாய் மகிழ்ந்தேலோரம்பாவாய் வளையன் நந்தகோபாலன் மருமகளே பின்னாய் கந்தங்கமயம் கோயிலே கலதிரவாய் வந்தெங்கம் கோயிலே பந்தல் மேல் பல்கால் குயிலனங்கள் கோவினகான் வந்தார் விரலை உண்மை துணன் பேர் பாட செந்தாமரை கையால் சீரார் வளை உழைப்பா வந்து திரவாய் மகிழ்ந்தேலோரம்பாவாய் கோட்டுக்கால் கட்டில் மேல் மெத்தண்ட பண்டியனத்தின் மேல் ஏறி கொத்தலர் பூங்கோல் நப்பிண்ட கொங்கை மேல் வைத்து கிடந்த வளர்மார் பாவாய் நீ உன்மனாளனை எத்தனையிலும் துயிலழவட்டாய் கான் எத்தனையிலும் பிரிவாத்தையில்லாயார் தத்துவம் அண்ணதகவேலோரம்பாவாய் மதற்கும் சென்ற கப்பன் கவிக்கும் கலியே துயிலையாய் செப்பமுடையாய் குலவுடையாய் எட்டார் கவப்பங்கடத்தம் விபலாய் செவ்வாய் சிறுமரங்கள் நப்பெண்ணங்காய் திரவே துயிலாய் உக்கவம் தட்டொலையும் துன்மனாளனை இப்போதே எம்ம நீராட்டேலோரம்பாவாய் பொங்கி மீதலைப்பாமாத்தாலே பால் கொரியம் வள்ளல் பெரும்பதற்காய் ஆக்க படைத்தான் மகனே அறுபதாய் ஊட்டமுடையாய் பெரியாய் தோற்றமாய் என்ன சுடரே துயிலாய் மாற்றார் உனக்கு வழிதொலைந்தன் பாசக்கண் ஆற்றாது வந்துன் நடிபணிமா போலே போற்றியாம் வந்தோம் புகழ்ந்தேலோரம்பாவாய் அபிமான பந்தபாய் வந்த நின் பள்ளி கட்டிற்கீழே கண்டபிருப்பார் போல் வந்த தலை செய்தோம் இன்னிடவாய் கேத தாமரை பூப்போலே மேல் வழியாவ திங்களம் ஆதித்தனம் எழுந்தார் போல் அங்கன் இரண்டும் கொண்டெங்கள் மேல் நோக்குதியே எங்கள் மேல் சாபமிழிந்தேலோரம்பாவாய் மாறுகள் மண்ணை கடந்திருந்தோம் சீரிய சிங்கம் மறைவத்த தேவியோக்கு நேர்மை பொங்க எப்பாடும் தேர்ந்ததே ஊரிடமென்று முழங்கு போதரமா போலே நீ போய் பூவண்ணா உன் கோயில் நின்னிங்கனே போந்தருளே கோப்புடைய சீரிய சிங்காசனத்திலிருந்து யாம் வந்த காரியம் ஆராய்ந்தருளேலோரம்பாவாய் மலமுழங்கில் மண்ணை கிடந்திருந்தோம் சீரிய சிங்கம் மறைவத்த தேவியோக்கு நேர்மை பொங்க எப்பாடும் தேர்ந்ததே ஊரிடமென்று போதரமா போலே நீ போய் பூவண்ணா உன் கோயில் நின்னிங்கனே போந்தருளே கோப்புடைய சீரிய சிங்காசனத்திலிருந்து யாம் வந்த காரியம் ஆராய்ந்தருளேலோரம்பாவாய் அடி போட்டு என்னங்க தென்னிலங்கத்தாய் திரள் போட்டு பொன்னத்து கடவுளை தாய் புகழ் போட்டு கண்ணுகுனிலா இருந்தாய் போத்தே வெந்த கிடக்கும் நின் கையில் வேல் போத்தே என்றென்றும் சேவகமே ஏத்தை பரகொள்வான் இன்னியாம் வந்தோம் இறங்கேலோரம்பாவாய் அடி போட்டு என்னங்க தென்னிலங்கை தாய் திரள் போட்டு பொன்னத்து கடவுளை தாய் புகழ் போட்டு கண்ணுகுனிலா இருந்தாய் உடையாடத்தாய் குணம் போத்தே வெந்த கிடக்கும் நின் கையில் வேல் போத்தே என்றென்றும் சேவகமே ஏத்தை பரகொள்வான் இன்னியாம் வந்தோம் இறங்கேலோரம்பாவாய் பிறந்து ஒரு ஒருத்தவகனாய் ஒளித்து உணர கடக்கிலா நாகில் தான் தீங்கு நினைந்த நிறப்பெண்ண நின்று நடவாலே உன்னை அறுத்திட்டு வந்தோம். தரதரதியாகில் திருத்தக்க செல்வம் சேவகமும் யாம் பாடி வருத்தமும் தேர்ந்து மகிழ்ந்தேலோரும் நீராடுவார் மேலையார் கேட்டுயாளத்தையெல்லாம் நடந்த பொருள் வராபாருண்ண வண்ணத்தும் சாலப் பெரும்பறையே பல்லாண்டு செப்பாரே கோல விளக்கே குடியே விதானமே ஆளினையாருளேலோரும் கோவிந்தா உந்தன்னை பாடி பலகொண்டையாம் பெருசம்மானம் நாடு பூதம் பரிசினால் என்றாக சுடகமே தோல்வலகே தோழே பல்கலனும் யாமணிவோம் ஆடையிழப்போம் அதன் பின்னே பால் சோறு உடனை பேது முழங்க வழிவார குடியிருந்து குளிர்ந்தேலோரும் வெள்ளஞ்சேர் கோவிந்தா உந்தன்னை பாடி பலகொண்டையாம் பெருசம்மானம் நாடு பூதம் பரிசினால் என்றாக சுடகமே தோல்வலகே தோடே பல்கலனும் யாமணிவோம் ஆடையிழப்போம் அதன் பின்னே பால் சோறு உடனை பேது முழங்க வழிவார குடியிருந்து குளிர்ந்தேலோரும் அறிவண்டுமில்லாதாய் குலத்தோன் நன்னை பிறகு பெருந்தனை புண்ணியம் யாமுடையோம் குறைவண்டுமில்லாத வேல் நமக்கிங்கொழிக்க ஒழியாது அறியாத பிள்ளைகளோ மண்மினால் உந்தன்னை சிறுபேர் அழைத்தனவும் சீரியருளாது இரவாணிதாராய் பறையலோரும் பாவைகள் பின்னதாரம் சேர்ந்தோம் அறிவண்டுமில்லாதாய் குலத்தோன் நன்னை பிறகு பெருந்தனை புண்ணியம் யாமுடையோம் குறைவண்டுமில்லாத கோவிந்தா வேல் நமக்கிங்கொழிக்க ஒழியாது அறியாத பிள்ளைகளோ மண்பினால் உந்தன்னை சிறுபேர் அழைத்தனவும் சீரியருளாது இரவாணிதாராய் பறை ஏலோரம்பாவாய் தாய கல்யாண நிறைய வேங்கடநிவாசாய மங்களம் ஸ்ரீவேங்கடநிவாசாய ஸ்ரீனிவாசாய வெங்கடேசாய நித்யாக சத்யானந்த ஜிதாத்மனே சர்வாந்தராத்மனே சதசர்வவிதே சர்வசக்தயே சர்வதேவனே சர்வாகவிஜயநாத வெங்கடேசாய பரஸ்மை பிரபலே போர்த்தகாமாய பரமாத்மனே பிரேந்திரபரதத்தாய வெங்கடேசாய ஆதாரதத்தமஸ்ராத்மனாத்மனாமனுபஸ்வதாம் அதிருப்தமதுரூபாய வெங்கடேசாய प्रागस्वजरणापुंसां शरण्यत्वेन भायन त्वयाकृते श्रीमद्वेङ्कटेश श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाचार्यपरैमदाचार्य पुरोगमै सर्वैः पूर्वैराचार्यै तत्सदायास्तु मङ्गलम्। ओम विश्वप्राणाय नमः, ओम विराट वपुषे नमः, ओम शेषाद्यन्वयाय नमः, ओम वशेषभक्तदुःख प्रणाशनाय नमः, ओम शेषस्तुत्याय नमः, ओम शेषशायिने नमः, ओम विशेषज्ञाय नमः, ओम विभुवे नमः, ओम स्वभुवे नमः, ओम विष्णवे नमः, ओम जिष्णवे नमः, ओम वर्धिष्णवे नमः, ओम उत्सहिष्णवे नमः, ओम सहिष्णुकाय नमः, ओम भ्राजिष्णवे नमः, ओम कृष्णवे नमः, ओम वर्तिष्णवे नमः, ओम भरिष्णुकाय नमः, ओम कालयन्त्रे नमः, ओम कालाय नमः, ओम कालगोप्त्रे नमः, ओम कालान्तकाय नमः, ओम अखिलाय नमः, ओम कालगम्याय नमः, ओम कालकण्ठवन्द्याय नमः, ओम कालगणेश्वराय नमः, ओम शंभवे नमः, ओम स्वयंभुवे नमः, ओम मम्बोजनाभजे नमः, ओम स्तंभितवारिधये नमः, ओम मम्बोजनन्दिनीजानजे नमः, ओम शोणाम्भोजपदप्रभाय नमः, ओम कम्बुग्रीवाय नमः, ओम शम्भरारिरूपाय नमः, ओम शम्भरजेक्षणाय नमः, ओम बिम्बाधराय नमः, ओम बिम्बरूपिणे नमः, ओम गुणपते नमः, ओम गुणगम्याय नमः, ओम गुणातीताय नमः, ओम गुणप्रियाय नमः, ओम दुर्गुणध्वंसकृते नमः, ओम सर्वसुगुणाय नमः, ओम गुणभासकाय नमः, ओम वीरद्वाससे नमः। ओम पारंपर्य शुभप्रदाय नमः। ओम ब्रह्मांड गर्भाय नमः। ओम ब्रह्मण्याय नमः। ओम ब्रह्मसुजाय नमः। ओम ब्रह्मभोजदाय नमः। ओम ब्रह्मस्तुत्याय नमः। ओम ब्रह्मवादने नमः। ओम ब्रह्मचर्यवरागणाय नमः। ओम सत्यव्रतार्थसन्तुष्टाय नमः। ओम सत्यरूपिणे नमः। ओम दशांगपदे नमः। ओम सोमकप्राणहारिणे नमः। ओम मानीताम्नायाय नमः। ओम अप्तसञ्चराय नमः। ओम देवासुरवरस्तुत्याय नमः। ओम पदन्मन्दरधारकाय नमः। ओम धन्वन्तरजय नमः। ओम कच्छपाङ्गाय नमः। ओम पयोनिधिविमन्थकाय नमः। ओम अमरामृतसन्धात्रे नमः। ओम कृतसम्मोहिने वपुषे नमः। ओम हरमोहकमायाविने नमः। ओम रक्षस्सन्दोभञ्जनाय नमः। ओम हिरण्याक्षविदारिणे नमः। ओम यज्ञाय नमः। ओम यज्ञविभावनाय नमः। ओम यज्ञीयोर्वे समुद्धर्त्रे नमः। ओम लीलाक्रोडाय नमः। ओम प्रतापपते नमः। ओम दण्डकासुरविध्वंसने नमः। ओम वक्रदंष्ट्राय नमः। ओम क्षमाधराय नमः। ओम गन्धर्वशापहरणाय नमः। ओम पुण्यगंधाय नमः। ओम विचक्षणाय नमः। ओम करालवक्त्राय नमः। ओम सोमार्कनेत्राय नमः। ओम षड्गुणवैभवाय नमः। ओम श्वेतघोणिने नमः। ओम घूर्णितभ्रुवे नमः। ओम गुर्गुरध्वनिविभ्रुवाय नमः। ओम द्राघेकसे नमः। ओम नीलकेशिने नमः। ओम जागृतम्बुजलोचनाय नमः। ओम गुणापते नमः। ओम गुणसम्मोहाय नमः। ओम महाकालाग्नि दीधितजय नमः। ओम ज्वाला करालवदनाय नमः। ओम महोल्काकुलवीक्षणाय नमः। ओम सदा निर्भिन्नमेघोघाय नमः। ओम दंष्ट्रारुद्वाक्तदिक्तटाय नमः। ओम उच्छ्वासाकृष्टभूतेशाय नमः। ओम निःश्वासत्यक्तविश्वसुजय नमः। ओम अन्तर्भुवज्जगद्गर्भाय नमः। ओम अनन्ताय नमः। ओम ब्रह्मकपालकृते नमः। ओम उग्राय नमः। ओम वीराय नमः। ओम महाविष्णवे नमः। ओम धरणाय नमः। ओम सर्वतोमुखाय नमः। ओम नृसिंहाय नमः। ओम भीषणाय नमः। ओम भद्राय नमः। ओम मृत्युमृत्यवे नमः। ओम सनातनाय नमः। ओम सभोस्तंभोद्भवाय नमः। ओम भीमाय नमः। ओम शिरोमालिने नमः। ओम महेश्वराय नमः। ओम द्वादशादित्यचूडालाय नमः। ओम कल्पधूमषडाक्षवजय नमः। ओम हिरण्यघोरस्थरभिन्नगाय नमः। ओम सिंहमुखाय नमः। ओम अनघाय नमः। ओम प्रह्लादवरदाय नमः। ओम धीमते नमः। ओम भक्तसङ्गप्रतिष्ठिताय नमः। ओम ब्रह्मरुद्रादि संसेव्याय नमः। ओम सिद्धसाध्य प्रपूजिताय नमः। ओम लक्ष्मीनृसिंहाय नमः। ओम देवेशाय नमः। ओम ज्वालाजिह्वान्द्रमालिकाय नमः। ओम खड्गने नमः। ओम महेश्वासने नमः। ओम खेडिने नमः। ओम कपालिने नमः। ओम मुसलिने नमः। ओम भलने नमः। ओम पाशने नमः। ओम शूरिणे नमः। ओम महाबाहवे नमः। ओम जलघ्नाय नमः। ओम रोगरुण्ठकाय नमः। ओम मौञ्जीसुजे नमः। ओम छत्रकाय नमः। ओम दण्डिने नमः। ओम कृष्णाजनधराय नमः। ओम वटवे नमः। ओम मधीतवेदाय नमः। ओम वेदान्तोद्वारकाय नमः। ओम ब्रह्मनैष्ठिकाय नमः। ओम महीनशयनप्रीताय नमः। ओम वासुदेयाय नमः। ओम अनघाय नमः। ओम मरजय नमः। ओम संवित्प्रियाय नमः। ओम सामभेद्याय नमः। ओम बलवेश्मप्रतिष्ठिताय नमः। ओम बलिक्षालित पादाब्जाय नमः। ओम विन्ध्याबलिविमानिताय नमः। ओम त्रिपादभूमिस्वीकर्त्रे नमः। ओम विश्वरूपप्रदर्शकाय नमः। ओम गुदत्रिवक्रमाय नमः। ओम स्वाङ्गणकपिण्डाण्डखर्पराय नमः। ओम पज्जातवाग्निधारापवित्युत जगत्त्रयाय नमः। ओम विधिसम्मानिताय नमः। ओम पुण्याय नमः। ओम दैत्ययोद्धे नमः। ओम जजोर्जिताय नमः। ओम सुरराज्यप्रदाय नमः। ओम शुक्रमुदवृदय नमः। ओम सुगेश्वराय नमः। ओम जामदग्न्याय नमः। ओम कुठारिणे नमः। ओम कार्तवीर्यविदारणाय नमः। ओम रेणुकायाश्वरोहारिणे नमः। ओम दुष्टक्षत्रियमर्दनाय नमः। ओम वर्चस्विने नमः। ओम दानशीलाय नमः। ओम धनुष्मते नमः। ओम ब्रह्मवित्तमाय नमः। ओम अच्युतग्राय नमः। ओम निग्रोधाय नमः। ओम समग्राय नमः। ओम दुष्टनिग्रहाय नमः। ओम रघुवंशसमुद्भूताय नमः। ॐ राघवाय नमः ॐ भरदाग्रजाय नमः ॐ कौसल्यातनयाय नमः ॐ रामाय नमः ॐ विश्वामित्रप्रियङ्कराय नमः ॐ ताटकारय नमः ॐ सुबाहुभ्याय नमः ॐ बलादिबलमन्त्रवते नमः ॐ हल्याशापविच्छेदने नमः ॐ प्रविष्टजनकालयाय नमः ॐ स्वयंवरसभासंस्थाय नमः ॐ जानकीपरिणेत्रे नमः ॐ जानकीधीशसंस्तुताय नमः ॐ जामदग्धतनूजातयोध्ये नमः ॐ अयोध्याधिपाग्रण्ये नमः ॐ पितृवाक्यप्रतिपालाय नमः ॐ तिक्तराज्याय नमः ॐ सलक्ष्मणाय नमः ॐ ससीताय नमः ॐ चित्रकूटस्थाय नमः ॐ भरतागतराज्यकाय नमः ॐ काकदर्पप्रहत्रे नमः ॐ दण्डकारण्यवासकाय नमः ॐ पंचवटी विहारिणे नमः ॐ स्वधर्म परिपोषकाय नमः ॐ विराटघ्ने नमः ॐ अगस्त्य मुख्यमुनिसम्मानिताय नमः ॐ पुंसे नमः ॐ इन्दुचापधराय नमः ॐ खड्गधराय नमः ॐ अक्षयसाधकाय नमः ॐ खरान्तकाय नमः ॐ दूषणारये नमः ॐ त्रिशिरस्करिभवे नमः ॐ वृषाय नमः ॐ शूर्पणखानासाच्छेत्रे नमः ॐ वल्कलधारकाय नमः ॐ जटापते नमः ॐ पन्नशालास्थाय नमः ॐ मारीचबलमर्दकाय नमः ॐ पक्षराकृसंवादाय नमः ॐ रवितेजसे नमः ॐ महाबलाय नमः ॐ शबरिजानीतफलभुजे नमः ॐ मनोमत्परितोषकाय नमः ॐ सुग्रीवाभयदायकाय नमः ॐ दैत्यकाय क्षेपणभासुराय नमः ॐ सप्तसालसमुच्छेत्रे नमः ॐ वालिकृते नमः ॐ कपिसंवृताय नमः ॐ भागसूनुकृतसेवाय नमः ॐ तक्तपम्पाय नमः ॐ कुशासनाय नमः ॐ बुधन्मधोरगाय नमः ॐ शूराय नमः ॐ विभीषणवरप्रदाय नमः ॐ सेतुकृते नमः ॐ दैत्यघ्ने नमः ॐ प्राप्तलङ्काय नमः ॐ अलङ्कारवते नमः ॐ मृतकाय शिरक्षेत्रे नमः ॐ कुम्भकर्णविमेदनाय नमः ॐ दशकण्ठशिरोध्वंसने नमः ॐ जाम्बवत्वमुखावुदाय नमः ॐ जानकीशाय नमः ॐ सुराध्यक्षाय नमः ॐ साकेतेशाय नमः ॐ पुण्यश्लोकाय नमः ॐ पुरातनाय नमः ॐ वेदवेद्याय नमः ॐ स्वापतीर्थनिवासकाय नमः ॐ लक्ष्मीसरःकेजलोलाय नमः ॐ लक्ष्मीशाय नमः ॐ लोकरक्षकाय नमः ॐ देवकीगर्भसम्भूताय नमः ॐ यशोदेक्षण लालिताय नमः ॐ वसुदेवकृतस्तोत्राय नमः ॐ नन्दगोपमनोहराय नमः ॐ चतुर्भुजाय नमः ॐ कोमलाङ्गाय नमः ॐ गदावते नमः ॐ नीलकुन्तलाय नमः ॐ पूतनाप्राणसंवर्त्रे नमः ॐ तृणावर्तविनाशनाय नमः ॐ गर्गारोपितनामाङ्काय नमः ॐ वासुदेवाय नमः ॐ मधोक्षुजाय नमः ॐ गोपिकास्तन्यवागिने नमः ॐ बलभद्रानुजाय नमः ॐ अच्युताय नमः ॐ वैयाघ्रनगभूषणाय नमः ॐ वत्सजिते नमः ॐ वत्सवर्धनाय नमः ॐ क्षीरसाराचरदाय नमः ॐ दधिभाण्ड प्रवदनाय नमः ॐ नवनीतावहर्त्रे नमः ॐ नीलनीरदभासुराय नमः ॐ बभीरदुष्टदौर्जन्याय नमः ॐ नीलपद्मनिभारणाय नमः ॐ वाजुदर्शितविश्वास्याय नमः ॐ विलोकनिबन्धनाय नमः ॐ नलकूपरशापान्ताय नमः ॐ गोधूलच्छुलिकाङ्गताय नमः ॐ गोसङ्गरक्षकाय नमः ॐ शेषाय नमः ॐ बृन्दारण्यनिवासनाय नमः ॐ वत्सान्तकाय नमः ॐ भगद्वेषिणे नमः ॐ दैत्याम्बुजमहानुलाय नमः ॐ महाजगरचण्डाग्रजे नमः ॐ शकटप्राणकण्टकाय नमः ॐ इन्दुदेव्याय नमः ॐ पुण्यगात्राय नमः ॐ खरजते नमः ॐ चण्डदीधितये नमः ॐ तालवक्त्रफलाशने नमः ॐ कालीजबलिदर्पघ्ने नमः ॐ नागपत्नीस्तुतिप्रीताय नमः ॐ प्रलम्बासुरखण्डनाय नमः ॐ दावाग्निफलहारिणे नमः ॐ फलहारिणे नमः ॐ गदाग्रजाय नमः ॐ गोपाङ्गनाचेलचोराय नमः ॐ पाथोलीलाविशारदाय नमः ॐ वंशगानप्रवीणाय नमः ॐ गोपीहस्ताम्बुजार्चिताय नमः ॐ मुनिपत्याकृताहाराय नमः ॐ मुनिश्रेष्ठाय नमः ॐ मुनिप्रियाय नमः ॐ गोवर्धनाजसन्धात्रे नमः ॐ सङ्कन्दनसमोपहाय नमः ॐ सदुद्यानविलासिने नमः ॐ रासक्रीडापरागणाय नमः। ओम वरुणाभ्यर्चिताय नमः। ओम गोपी प्रार्थिताय नमः। ओम पुरुषोत्तमाय नमः। ओम मक्रूरसंप्रीताय नमः। ओम कुब्जा यौवनदायकाय नमः। ओम मुष्टिघोर प्रहारिणे नमः। ओम चाणूरोदार धारणाय नमः। ओम मल्लयुद्धाग्रकन्याय नमः। ओम पितृबंधन मोचकाय नमः। ओम मत्तमातंकपञ्चास्याय नमः। ओम कंसग्रीवानुकृन्दाय नमः। ओम उग्रसेन प्रतिष्ठात्रे नमः। ओम रत्नसंवासनस्थिताय नमः। ओम कालनेमि खलद्वेषणे नमः। ओम मुचुकुन्दवरप्रदाय नमः। ओम सारसेवसुद्धर्ष राजस्मय निवारणाय नमः। ओम रुक्मिगर्वापहारिणे नमः। ओम रुक्मिणीनगणोत्सवाय नमः। ओम प्रद्युम्नजनकाय नमः। ओम कामिने नमः। ओम प्रद्युम्नाय नमः। ओम द्वारकाधिपाय नमः। ओम मन्याहर्त्रे नमः। ओम महामायाय नमः। ओम जाम्बवत्कृशङ्कराय नमः। ओम जाम्बूनजाम्बरधराय नमः। ओम गम्याय नमः। ओम जाम्बवते विभवे नमः। ओम कालिन्दी प्रजुत रामकेलये नमः। ओम गुञ्जापतंसकाय नमः। ओम मन्दारसुमनोभास्पते नमः। ओम शुचेशाभीष्टदायकाय नमः। ओम सत्राजन् मानसोल्लासने नमः। ओम सत्यजानये नमः। ओम शुभोवहाय नमः। ओम शतधन्वहराय नमः। ओम सिद्धाय नमः। ओम पाण्डवप्रियकोत्सवाय नमः। ओम भद्रप्रियाय नमः। ओम सुभद्राय भ्रात्रे नमः। ओम नाग्नजिते विभवे नमः। ओम किरीटकुण्डलधराय नमः। ओम कल्पपल्लवलालिताय नमः। ओम भीष्मी प्रणयभाषापते नमः। ओम मित्रविन्दाधिपाय नमः। ओम अभयाय नमः। ओम सुमूर्तिकेलसम्प्रीताय नमः। ओम लक्ष्मणोदार मानसाय नमः। ओम प्राग्ज्योतिषावत्पुंसने नमः। ओम तत्सैन्यान्तकाय नमः। ओम मृताय नमः। ओम भूमिस्तुताय नमः। ओम भूरिभोगाय नमः। ओम भूषणाम्बरसंयुताय नमः। ओम भगुरामाकृताह्लादाय नमः। ओम गन्धमाल्यानुलेपनाय नमः। ओम नारदादुष्टचरिताय नमः। ओम देवेशाय नमः। ओम विश्वराजाय नमः। ओम गुरवे नमः। ओम भानुबाहुविदारणाय नमः। ओम तापज्वलविनाशनाय नमः। ओम विशोत्पर्शचित्रे नमः। ओम भव्यट्ठाय नमः। ओम शिववास्तुष्टमानसाय नमः। ओम महेशज्वर संस्तुताय नमः। ओम श्रीतज्वरभयान्तकाय नमः। ओम मृगराजोद्वारकाय नमः। ओम पौण्ड्रकाधिपदोज्जताय नमः। ओम विबुधारिच्छलोद्विग्न ब्राह्मणेषु दयापराय नमः। ओम जलासन्धफलद्वेषणे नमः। ओम केशिदैत्यभयङ्कराय नमः। ओम चक्रिणे नमः। ओम चैद्यान्तकाय नमः। ओम सभ्याय नमः। ओम राजबन्धविमोचकाय नमः। ओम राजसूय हविर्भोक्त्रे नमः। ओम स्निग्धाङ्गाय नमः। ओम शुभलक्षणाय नमः। ओम दानाभक्षणसम्प्रीताय नमः। ओम कुचेलाभीष्टदायकाय नमः। ओम सत्त्वादिगुण गम्भीराय नमः। ओम द्रौपदी मानरक्षकाय नमः। ओम भीष्मध्येयाय नमः। ओम भक्तवश्याय नमः। ओम भीमपूज्याय नमः। ओम दजानध्वजाय नमः। ओम दन्तवक्त्रसरिक्षेत्रे नमः। ओम कृष्णाय नमः। ओम कृष्णसखाय नमः। ओम स्वराजाय नमः। ओम वैजयन्ती प्रमोदिने नमः। ओम बर्हिबर्ह विभूषणाय नमः। ओम पार्थकौरव संधानकारिणे नमः। ओम दुःशासनान्तकाय नमः। ओम बुद्धाय नमः। ओम विशुद्धाय नमः। ओम सर्वज्ञाय नमः। ओम कृतहिंसाविनिन्दिकाय नमः। ओम त्रिपुरस्त्रीमानभङ्गाय नमः। ओम सर्वशास्त्र विशारदाय नमः। ओम निर्विकाराय नमः। ओम निर्ममाय नमः। ओम निराभासाय नमः। ओम निरामयाय नमः। ओम जगन्मोहकधर्मिणे नमः। ओम दिग्वस्त्राय नमः। ओम दिक्पदेश्वराय नमः। ओम कलकले नमः। ओम म्लेच्छप्रहर्त्रे नमः। ओम दुष्टनिग्रहकारकाय नमः। ओम धर्मप्रतिष्ठाकारिणे नमः। ओम चातुर्वर्ण्य विभागकृते नमः। ओम युगान्तकाय नमः। ओम युगाक्रान्ताय नमः। ओम युगकृते नमः। ओम युगभासकाय नमः। ओम कामारजय नमः। ओम कामकारणे नमः। ओम निष्कामाय नमः। ओम कामितार्थदाय नमः। ओम सवितुर्वरेण्याय वर्गसाय नमः। ओम शार्ङ्गिने नमः। ओम वैकुण्ठमन्दिराय नमः। ओम भयग्रीवाय नमः। ओम कैटभारजय नमः। ओम गात्माय नमः। ओम गजरक्षकाय नमः। ओम सर्वसंशयविच्छेत्रे नमः। ओम सर्वभक्तसमुत्सुकाय नमः। ओम कवर्दिने नमः। ओम कामहारिणे नमः। ओम कलाजय नमः। ओम काष्ठाजय नमः। ओम स्मृतजय नमः। ओम धृतजय नमः। ॐ मनादये नमः। ॐ अप्रमेयौजसे नमः। ॐ प्रधानाय नमः। ॐ सन्नरूपाय नमः। ॐ निर्लेपाय नमः। ॐ निःस्पृहाय नमः। ॐ प्रसङ्गाय नमः। ॐ निर्भयाय नमः। ॐ नीतिपारकाय नमः। ॐ निष्पेष्याय नमः। ॐ निष्क्रियाय नमः। ॐ शान्ताय नमः। ॐ निधजाय नमः। ॐ निष्प्रपञ्चाय नमः। ॐ नयाय नमः। ॐ कर्मणे नमः। ॐ अकर्मणे नमः। ॐ विकर्मणे नमः। ॐ कर्मोत्सवे नमः। ॐ कर्मभावनाय नमः। ॐ कर्माङ्गाय नमः। ॐ कर्मविन्यासाय नमः। ॐ कर्मविन्यासाय नमः। ॐ महाकर्मणे नमः। ॐ महाव्रतने नमः। ॐ कर्मभुजे नमः। ॐ कर्मफलदाय नमः। ॐ नभसो ज्योतिषे नमः। ॐ नभस्वते नमः। ॐ निर्नभसे नमः। ॐ नभसे नमः। ॐ नभवे नमः। ॐ विभवे नमः। ॐ प्रभवे नमः। ॐ शम्भवे नमः। ॐ महेशसे नमः। ॐ भूर्भुवाकृतये नमः। ॐ महानन्दाय नमः। ॐ महाशूराय नमः। ॐ महाराशये नमः। ॐ महोत्सवाय नमः। ॐ महाक्रोधाय नमः। ॐ महाज्वालाय नमः। ॐ महाशान्ताय नमः। ॐ महागुणाय नमः। ॐ सत्यव्रताय नमः। ॐ सत्यपराय नमः। ॐ सत्यसन्धाय नमः। ॐ सदाङ्गतये नमः। ॐ सत्येशाय नमः। ॐ सत्यसङ्कल्पाय नमः। ॐ सत्यचारित्रलक्षणाय नमः। ॐ मन्तश्चराय नमः। ॐ मन्तरात्मने नमः। ॐ चिदात्मकाय नमः। ॐ रोचनाय नमः। ॐ रोचमानाय नमः। ॐ साक्षिणे नमः। ॐ शौर्यये नमः। ॐ जनार्दनाय नमः। ॐ मुकुन्दाय नमः। ॐ नन्दनिष्पन्दाय नमः। ॐ स्वर्णबिन्दवे नमः। ॐ पुरन्दराय नमः। ॐ मरिन्दमाय नमः। ॐ सुमन्दाय नमः। ॐ कुन्दमन्दार हासवते नमः। ॐ सञ्जनारूढचण्डाङ्गाय नमः। ॐ आनन्दने नमः। ॐ नन्दनन्दनाय नमः। ॐ मनसूजानन्दनाय नमः। ॐ वक्त्रनेत्रानन्दनाय नमः। ॐ सुनन्दपते नमः। ॐ शङ्खपते नमः। ॐ पङ्कजकराय नमः। ॐ कुङ्कुमाङ्काय नमः। ॐ जयाङ्कुशाय नमः। ॐ अम्भोजमकरन्दाभ्याय नमः। ॐ निष्पङ्काय नमः। ॐ मगुरुमङ्गलाय नमः। ॐ इन्द्राय नमः। ॐ चन्द्राय नमः। ॐ चन्द्ररथाय नमः। ॐ भजचन्द्राय नमः। ॐ चन्द्रभासकाय नमः। ॐ भुवेन्द्राय नमः। ॐ इन्द्रराजाय नमः। ॐ वागीन्द्राय नमः। ॐ चन्द्रलोचनाय नमः। ॐ प्रतीचे नमः। ॐ पराचे नमः। ॐ परन्धाम्ने नमः। ॐ अपारवाचे नमः। ॐ पारगामिने नमः। ॐ परावराय नमः। ॐ परावराय नमः। ॐ सहस्रते नमः। ॐ अर्थदात्रे नमः। ॐ सहनाय नमः। ॐ साहसिने नमः। ॐ जगने नमः। ॐ तेजस्विने नमः। ॐ वाजुषगने नमः। ॐ तपस्विने नमः। ॐ तापसोत्तमाय नमः। ॐ ऐश्वर्योद्भूतकृते नमः। ॐ भूतजे नमः। ॐ ऐश्वर्याङ्ग कलाभवते नमः। ॐ अम्बोजुषागिने नमः। ॐ भगवते नमः। ॐ सर्वज्ञाय नमः। ॐ सामपारगाय नमः। ॐ महायोगिने नमः। ॐ महाधीराय नमः। ॐ महाभोगिने नमः। ॐ महाप्रभवे नमः। ॐ महावीराय नमः। ॐ महादुष्टजय नमः। ॐ महापुष्टजय नमः। ॐ महागुणाय नमः। ॐ महादेवाय नमः। ॐ महाबाहवे नमः। ॐ महाधर्माय नमः। ॐ महेश्वराय नमः। ॐ समीपगाय नमः। ॐ दूरगामिने नमः। ॐ स्वर्गमार्गनिर्गलाय नमः। ॐ नगाय नमः। ॐ नगधराय नमः। ॐ नागाय नमः। ॐ नागेशाय नमः। ॐ नागबालकाय नमः। ॐ हिरण्मयाय नमः। ॐ सुन्दरेजसे नमः। ॐ हिरण्याक्षसे नमः। ॐ हिरण्यदाय नमः। ॐ गुणगण्याय नमः। ॐ शरण्याय नमः। ॐ पुण्यकीर्तये नमः। ॐ पुराणगाय नमः। ॐ जन्यभृते नमः। ॐ जन्यसन्नद्धाय नमः। ॐ दिव्यपञ्चायुधाय नमः। ॐ विष्णवे नमः। ॐ दौर्जन्यभङ्गाय नमः। ॐ पर्जन्याय नमः। ॐ सौजन्यनिलयाय नमः। ॐ अलयाय नमः। ॐ जलन्धरान्तकाय नमः। ॐ महामनसे नमः। ॐ भस्मदैत्यनाशने नमः। ॐ श्रेष्ठाय नमः। ॐ शमिष्ठाय नमः। ॐ द्रागिष्ठाय नमः। ॐ गरिष्ठाय नमः। ॐ गरुडध्वजाय नमः। ॐ ज्येष्ठाय नमः। ॐ दृढिष्ठाय नमः। ॐ वरिष्ठाय नमः। ॐ द्रागेकसाय नमः। ॐ प्रणवाय नमः। ॐ फलिने नमः। ॐ सम्प्रदायकराय नमः। ॐ स्वामिने नमः। ॐ सुरेशाय नमः। ॐ माधवाय नमः। ॐ मधवे नमः। ॐ निर्निमेषाय नमः। ॐ विधये नमः। ॐ वेधसे नमः। ॐ बलवते नमः। ॐ जीवनाय नमः। ॐ बलने नमः। ॐ स्मर्त्रे नमः। ॐ श्रोत्रे नमः। ॐ विकर्त्रे नमः। ॐ ध्यात्रे नमः। ॐ नेत्रे नमः। ॐ समाय नमः। ॐ वसमाय नमः। ॐ होत्रे नमः। ॐ पौत्रे नमः। ॐ महावक्त्रे नमः। ॐ रन्त्रे नमः। ॐ मन्त्रे नमः। ॐ खलान्तकाय नमः। ॐ दात्रे नमः। ॐ ग्रायत्रे नमः। ॐ मात्रे नमः। ॐ नियन्त्रे नमः। ॐ अनन्तवैभवाय नमः। ॐ गोत्रे नमः। ॐ गोपगित्रे नमः। ॐ मन्त्रे नमः। ॐ धम्मजागरित्रे नमः। ॐ धवाय नमः। ॐ कर्त्रे नमः। ॐ क्षेत्रकराय नमः। ॐ क्षेत्रप्रदाय नमः। ॐ क्षेत्रज्ञाय नमः। ॐ आत्मभिदे नमः। ॐ क्षेत्रिणे नमः। ॐ क्षेत्रहराय नमः। ॐ क्षेत्रप्रजाय नमः। ॐ क्षेमकराय नमः। ॐ मरुदे नमः। ॐ भक्तिप्रदाय नमः। ॐ मुक्तिदायिने नमः। ॐ शक्तिदाय नमः। ॐ मुक्तिदायकाय नमः। ॐ शक्तिगते नमः। ॐ मौक्तिकसद्गुरे नमः। ॐ सूक्तते नमः। ॐ माम्नागसूक्तिदाय नमः। ॐ धनञ्जयाय नमः। ॐ धनाध्यक्षाय नमः। ॐ धनिकाय नमः। ॐ धनदाधिपाय नमः। ॐ महाधनाय नमः। ॐ महामानिने नमः। ॐ दुर्योधनविमानिताय नमः। ॐ रत्नकराय नमः। ॐ रत्नरोचिषे नमः। ॐ रत्नगर्भाश्रयाय नमः। ॐ शुचये नमः। ॐ रत्नसारुणदये नमः। ॐ मोदरत्नवासे नमः। ॐ रत्नकङ्कणाय नमः। ॐ मन्तर्लक्ष्याय नमः। ॐ मन्तरभ्यासने नमः। ॐ मन्तर्धेयाय नमः। ॐ जुतासनाय नमः। ॐ अन्तरङ्गाय नमः। ॐ दयापते नमः। ॐ मन्तर्मायाय नमः। ॐ महार्णवाय नमः। ॐ सरसाय नमः। ॐ सिद्धरसिकाय नमः। ॐ सिद्धजय नमः। ॐ सिद्ध्याय नमः। ॐ सुदाङ्गजय नमः। ॐ वायुप्रदाय नमः। ॐ महाविष्णुते नमः। ॐ वर्चस्पते नमः। ॐ वसुधेपतये नमः। ॐ अष्टश्रजय नमः। ॐ अष्टभागाय नमः। ॐ अष्टगुव्याप्त यशसे नमः। ॐ वृतने नमः। ॐ अष्टापदाय नमः। ॐ सुवर्णाभाय नमः। ॐ अष्टमूर्तये नमः। ॐ त्रिमूर्तिमते नमः। ॐ स्वप्नाय नमः। ॐ स्वप्नगाय नमः। ॐ स्वप्नाय नमः। ॐ सुस्वप्नफलदायकाय नमः। ॐ दुःस्वप्नध्वंसकाय नमः। ध्वस्तदुर्निमित्ताय नमः। ॐ शिवङ्कराय नमः। ॐ सुवर्णवर्णाय नमः। ॐ सम्भाव्याय नमः। ॐ वन्यताय नमः। ॐ वर्णसम्मुखाय नमः। ॐ सुवर्णमुखरेतीर शिवध्यातपदाम्बुजाय नमः। ॐ दाक्षायणीवतस्तुत्याय नमः। ॐ दुर्वासोदुष्टगोचराय नमः। ॐ अम्बरीशवरप्रीताय नमः। ॐ महाकृतिविभञ्जनाय नमः। ॐ महाभिचारकध्वंसने नमः। ॐ कालसर्पभयान्तकाय नमः। ॐ सुदर्शनाय नमः। ॐ कालमेघश्यामाय नमः। ॐ श्रीमन्तविभाविताय नमः। ॐ हेमाम्बुज सरस्नायिने नमः। ॐ श्रीमनोभाविताकृतये नमः। ॐ श्रीप्रदत्ताम्बुजसग्ने नमः। ॐ श्रीकेलये नमः। ॐ श्रीनिधये नमः। ॐ भवाय नमः। ॐ श्रीप्रदाय नमः। ॐ वामनाय नमः। ॐ लक्ष्मीनायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ सन्तृप्ताय नमः। ॐ तर्पिताय नमः। ॐ तीर्थस्नातृ सौख्यप्रदर्शकाय नमः। ॐ अगस्तसुसंमृष्टाय नमः। ॐ धृताव्यक्तभावनाय नमः। ॐ कपिलार्चिषे नमः। ॐ कपिलपते नमः। ॐ तुस्नादागविपाटनाय नमः। ॐ विशाखवजे नमः। ॐ कपिस्वामि मनोन्तस्थित विग्रहाय नमः। ॐ वह्निप्रदाय नमः। ॐ मृत्युसम्भवाय नमः। ॐ जनलोकविधायकाय नमः। ॐ वह्निप्रदाय नमः। ॐ वन्यतेजसे नमः। ॐ शुभाभीष्टप्रदाय नमः। ॐ यमुने नमः। ॐ वारुणक्षेत्रलयाय नमः। ॐ वरुणाय नमः। ॐ वारुणार्चिताय नमः। ॐ वायुस्थानकृताभासाय नमः। ॐ वायुगाय नमः। ॐ वायुसम्भृताय नमः। ॐ यमान्तकाय नमः। ॐ अभिजननाय नमः। ॐ यमलोकनिवारणाय नमः। ॐ यमुनामग्रगण्याय नमः। ॐ संयमिने नमः। ॐ जनभाविताय नमः। ॐ इन्द्रोद्यानसमीपस्थाय नमः। ॐ विषयाय नमः। ॐ प्रभवे नमः ॐ पक्षिरात्सरसीवासाय नमः ॐ अक्षय्यनिधिकोशकृते नमः ॐ स्वामितीर्थकृतावासाय नमः ॐ स्वामिध्ययाय नमः ॐ मदोक्षजाय नमः ॐ पुराहाद्दिष्टतीर्थावि सेविताङ्घ्रिसरोरुहाय नमः ॐ पाण्डुतीर्थाभिषिक्ताङ्गाय नमः ॐ युधिष्ठिरफलप्रदाय नमः ॐ भीमान्तःकरुणारूढाय नमः ॐ श्वेतवाहनसख्यपते नमः ॐ नकुलाभगदायकाय नमः ॐ माद्यसादेवाभिवन्दिताय नमः ॐ कृष्णाशपथ सन्धात्रे नमः ॐ कुन्तेस्तुतिराय नमः ॐ दमने नमः ॐ नारदादिमुनिस्तुत्याय नमः ॐ नृत्यकर्मपरागिणाय नमः ॐ दर्शिताव्यक्तरूपाय नमः ॐ वीरनाथप्रमोचिताय नमः ॐ षट्कोटितीर्थचर्यापते नमः ॐ देवतीर्थकृताश्रमाय नमः ॐ बिल्वामनजलस्नागिने नमः ॐ सरस्वत्यम्बुसेविताय नमः ॐ तुम्बुरोदकसंस्पर्श जलचित्ततमोपहाय नमः ॐ मत्स्यभावनकूर्माजतीर्थराजाय नमः ॐ पुराणभृते नमः ॐ शक्रध्वजपदाम्बुजाय नमः ॐ शङ्खपूजितपादुकाय नमः ॐ रामतीर्थविहारिणे नमः ॐ बलभद्रप्रतिष्ठिताय नमः ॐ जामदग्धतीर्थ जनशेषदर्पिताय नमः ॐ पापापहारिकीलाल सुस्नातागविपाडनाय नमः ॐ नमो गङ्गाभिषिक्ताय नमः ॐ नागतीर्थाभिषेकपते नमः ॐ कुमारधारातीर्थस्थाय नमः ॐ मुडिवेशाय नमः ॐ सुमेखलाय नमः ॐ वृद्धस्य सुकुमारत्वप्रदाय नमः ॐ सौन्दर्यपते नमः ॐ सुखिने नमः ॐ प्रियंवदाय नमः ॐ महाकुक्षये नमः ॐ इक्ष्वाकुकुलनन्दनाय नमः ॐ नीलगोक्षीरधाराभुवे नमः ॐ वराहाचरणायकाय नमः ॐ भरद्वाजप्रतिष्ठापते नमः ॐ बृहस्पतिविमानिताय नमः ॐ भञ्जनाकृतपूजापते नमः ॐ आञ्जनेयकरार्चिताय नमः ॐ भञ्जनाथनिवासाय नमः ॐ मुञ्जकेशाय नमः ॐ पुरन्दराय नमः ॐ किन्दवद्भगसम्बन्ध मोक्षप्रदायकाय नमः ॐ वैखानसमकारम्भाय नमः ॐ वृषज्ञेयाय नमः ॐ वृषाचलाय नमः ॐ वृषगाजप्रवेत्रे नमः ॐ क्रीडानाचार्यम्भवाय नमः ॐ संवर्चलेयविन्यस्तराज्याय नमः ॐ नारायणप्रियाय नमः ॐ दुर्मेधभञ्जकाय नमः ॐ प्राज्ञाय नमः ॐ ब्रह्मोत्सव महोत्सुकाय नमः ॐ सुभद्रपते नमः ॐ भद्रासुरसुरक्षेत्रे नमः ॐ भद्रक्षेत्रे नमः ॐ हृदयाक्षिणसन्नाहाय नमः ॐ शङ्कराजन्यतुष्टिदाय नमः ॐ स्थानुस्थाय नमः ॐ वनितेयाङ्गभाविताय नमः ॐ शरीरपते नमः ॐ भोगेन्द्रभोगसंस्थानाय नमः ॐ ब्रह्मादिगुणसेविताय नमः ॐ सहस्राट्कच्छदाभास्वद्वानान्त स्थिताय नमः ॐ गुरुणे नमः ॐ विश्वक्षेणकृतस्तोत्राय नमः ॐ चनन्दनवरीवृताय नमः ॐ जाह्नव्याजनदेशव्याय नमः ॐ शनेशाद्यनिबन्धिताय नमः ॐ सुनाङ्गनानित्यवराय नमः ॐ गन्धर्वोद्गागणप्रियाय नमः ॐ रागेन्दुसङ्काशनघाय नमः ॐ कोमलाङ्गसरोरुहाय नमः ॐ कच्छपप्रदाय नमः ॐ कुन्दगुल्फलाय नमः ॐ स्वच्छकूर्पराय नमः ॐ शुभङ्कराय नमः ॐ मेदरस्वर्णवस्त्राढ्य कटिदेवस्थमेखलाय नमः ॐ प्रोलतच्छुरकाभास्मत्करिदेशाय नमः ॐ अनन्तवद्युतस्थारणाभये नमः ॐ मौक्तिकमालिकाय नमः ॐ मन्दारचाम्पेयमालिने नमः ॐ रत्नाभरणसम्प्रदाय नमः ॐ लम्बयज्ञोपवीतने नमः ॐ चन्द्रश्रीखण्डलेपते नमः ॐ भ्रदाय नमः ॐ अभयदाय नमः ॐ चक्रणे नमः ॐ शङ्खिने नमः ॐ कौस्तुभदीप्तिपते नमः ॐ श्रीवत्साङ्गितवक्षस्काय नमः ॐ लक्ष्मीसंस्थितउत्तडाय नमः ॐ नीलोत्पन्निभाकाराय नमः ॐ शोणाम्भोजसमाननाय नमः ॐ कोटिमन्मदलावण्याय नमः ॐ चन्द्रिकास्मित पूरिताय नमः ॐ सुधा स्वच्छोर्ध्वपुण्ड्राय नमः ॐ कस्तूरीतिलकाञ्चिताय नमः ॐ पुण्डरीकेक्षणाय नमः ॐ स्वच्छाय नमः ॐ मौनिशोमविराजिताय नमः ॐ पद्मस्थाय नमः ॐ पद्मनाभाय नमः ॐ सोममण्डलकाय नमः ॐ बुधाय नमः ॐ वह्निमण्डलकाय नमः ॐ सूर्याय नमः ॐ सूर्यमण्डल संस्थिताय नमः ॐ श्रीपतये नमः ॐ भूभिजानये नमः ॐ विमलाद्यपसम्प्रदाय नमः ॐ जगत्कुटुम्बजनित्रे नमः ॐ रक्षकाय नमः ॐ कामदप्रदाय नमः ॐ अवस्था। विश्वधात्रीयन्त्रे नमः। ॐ विश्वतेजस्वरूपपते नमः। ॐ गुप्तये नमः। ॐ ज्ञेयाय नमः। ॐ ज्ञानगम्याय नमः। ॐ ज्ञानातीताय नमः। ॐ सुराधिकाय नमः। ॐ ब्रह्माण्डान्तर्बहिर्व्याप्ताय नमः। ॐ वेङ्कटाद्रिगदाधराय नमः। ॐ लक्ष्मी वेङ्कटेशार्पणमस्तु। ॐ श्रियै नमः। ॐ लोकधात्रे नमः। ॐ ब्रह्ममात्रे नमः। ॐ पद्मनेत्राय नमः। ॐ पद्ममुखे नमः। ॐ प्रसन्नमुख पद्माय नमः। ॐ पद्मकान्ते नमः। ॐ बिल्ववनस्थाय नमः। ॐ विष्णुपत्न्यै नमः। ॐ विचित्रक्षोमधारिण्यै नमः। ॐ प्रतिश्रौण्यै नमः। ॐ पक्वबिल्व फलापीनतुङ्गस्तन्यै नमः। ॐ सुरक्तपद्मपत्राव करवाततलाय नमः। ॐ शुभाय नमः। ॐ सुरत्नाङ्गदकेयूरकाञ्चीनूपर शोभिताय नमः। ॐ यक्षकर्दमसल्लिप्त सर्वाङ्गाय नमः। ॐ कटकोज्ज्वलाय नमः। ॐ माङ्गल्याभरणैश्चित्रैर्मुक्ताहारे विभूषिताय नमः। ॐ ताडङ्कैरवदंशैश्च शोभमानमुखाम्बुजाय नमः। ॐ हरिवल्लभाय नमः। ॐ मुक्तिदुस्सामरूपाय नमः। ॐ पद्मावत्यै नमः। ॐ श्रीं श्रीं श्रियै नमः। ॐ चरणं पवित्रं विदतं पुराणं येन भूतस्तरज दुष्कृतानि तेन पवित्रेण शुद्धेन भूताः अधिवाप्नानमराजन्तरेम लोकः सत्त्वारमर्च्यमत्पवित्रं ज्योतिष्मद्भ्राजमानं महस्वद् अमृतः सदा रामगुदादोहमानं शरणं मा लोके अच्युतां ददातु तद्विष्णोः परमं पदं सदा पश्यन्ति सूरजाः दिवेव चक्षुरादातुं तद्विप्रासोपमन्यवो जागृवां तत्समुन्दते विष्णोर्यत्पारमं पदं पर्याप्ता अनन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहर्भवति सर्वस्याप्तै सर्वस्य जित्तै सर्वमेव तेनाप्नोति सर्वं जयति। हरि ओम्। स्वामिनः दुस्तुमन्त्रार्थाः सत्या सहफलाः समृद्धाः सन्ति भवन्तो महान्तो गृह्णन्तु। अस्य देवदेवस्वतो नारायणस्य श्रियप्रदे पुरुषोत्तमस्य सकलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनील अलर्मेल् मङ्गासमेत श्री श्रीनिवासस्वामिनः नित्यं पूर्णाराधनं भूताजिति भवन्तो महान्तो गृह्णन्तु। नित्योत्सव वक्षोत्सव मासोत्सव संवत्सरोत्सवाः अहरहर विवृत्तिप्रदो भूजाजिति भवन्तो महान्तो गृह्णन्तु। प्रातराराधनेन भगवान् सर्वात्मकः सुप्रेतः सुप्रसन्नो वरदो भूत्वा वसिष्ठगोत्रोद्भवस्य किरण कुमार शर्मणः सर्वेषां कैङ्कर्यपराणां सकुटुम्बस्य क्षेमस्थैर्यधैर्यवीर्यविजय अभय आयुरारोग्य ऐश्वर्यादिवृद्धिप्रदो भूजाजिति भवन्तो महान्तो गृह्णन्तु। सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु सत्या एता आजुजः सन्तु सकलकल्याणसमृद्धिरस्तु। वीणाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि। हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं व्यङ्कटेश प्रयच्छ प्रयच्छ। Go.